ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಎಲ್ಲರಿಗೂ ಯುಗಾದಿ ಹಬ್ಬದ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು ನಾನು ಈ ದಿನ ಸೌಂದರ್ಯ ಲಹರಿಯ ಏಳನೇ ಭಾಗ ಅಂದರೆ ಅರವತ್ತೊಂದನೇ ಶ್ಲೋಕದಿಂದ ಎಪ್ಪತ್ತನೇ ಶ್ಲೋಕದವರೆಗೂ ಪಾರಾಯಣ ಮಾಡ್ತಾ ಇದ್ದೇನೆ ಅಸೌಸಾವಂಶ ತುಹಿನ ಗಿರಿ ವಂಶಧ್ವಜಪಟೀ ತ್ವದೀಯೋ ನೇದಿಯ फलतु फलमस्माकमुचितं वः अत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्याय तासां बहिरपि च मुक्ता मणिधरः <coughs> प्रकृत्या रक्तायाः तव सुदतिदन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीः अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छम् निशि निशिभृशं काञ्जिकदिया अविश्रान्तं पत्युः रेडन जपा, जपा पुष्पच्छाय तव जननिजिह्वा जयति सा स्फटिकदृशद च च विमयि सरस्वत्यामूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्याना अपहृतशिरस्तैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहरनिर्माल्यविमुखै विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकपलः विपञ्च्या गायन्ति विविधमपदानं पशुपते त्वया रब्धे वक्तुं त्वदीयैर्माधुर्यैः अपलपिततन्त्री कलरवा निजाम् वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तु गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्दं गिरिसुते कथं का कारं भ्रूमः तव चुबुकमौपम्यरहितं भुजाश्लेषान्नित्यम् पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं का स्वतश्वेता कालागरु बहुलजम्बालमलिना मृणालीलालीत्यं वहति यदधो हारलतिका गलेरेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्याप्रतिभुवः विराजन्ते मधुररागाकरभुवा त्रयाणां ग्रा स्थितिनियमसीमान इव ते वृणालीमृध्वीनां तव भुजलतानां चतसृणां चतुर्भि सौन्दर्यम् सरसिजभवस्तौति वदनैः न सन्त्रस्यन् प्रथममथनादन्धकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पण